भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः प्रवर्ते च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिपिभिष्टाय च नमो मेधुष्टमाय च शुभरे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिगाय च नमः शीघ्रियाय च शीघ्राय च नमः ऊन्याय च वस्त्रन्याय च नमः स्रोतस्याय च प्रीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पकल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमो उर्भज्याय च